एषा देवा सत्यं हन्तना महासुरागं शीघ्रेण मम प्रीतं चण्डिकाय ओं चण्डिकाय नमः स्वाहा। ततो देवी शरीरः विष्णुरः विष्णुं चण्डिका रक्तनं शिवः ओं चण्डिकाय नमः स्वाहा। सा चः धूम्रलोचनं रक्तः शक्तिराजितं तूतत्वाहं गच्छः भगवनहं पातुलं शुम्भानिशुम्भाय ओं चण्डिकाय नमः स्वाहा। त्रैलोक्यः मित्रणं लमित्रणं देवः सन्तुतं हमित्रणभर्जितं लीलां प्रताते पातलं युतः जीवितं विचिता ओं चण्डिकाय नमः स्वाहा। बलावले पठाते चेतृणा बन्धो युद्धा कण्ठेन तथा गच्छतं तृणा वच्छतं पिशे पिशिते नः वः ओं चण्डिकाय नमः स्वाहा। यथो नियुक्तां दत्यानहे तथा दिव्या दिव्य शुभ्यं त्वं शिवदूत्याय लोके समुद्रं ख्यातनं मागतां चण्डिकाय नमः स्वाहा। तेभ्यं ऋषित्रा वचः देव्यं सर्वख्यात्रं महासुरा आयतनं जगत्तः कात्यानि स्थितां चण्डिकाय नमः स्वाहा। तथा पृथिवी वेगावातनां सततं पृथ्वाभिः पर्चः सुरारुद्रासि देवी नमः ओं चण्डिकाय नमः स्वाहा। या सा च नः दानवृतनं बाणा शक्तिः वसुधनं दान चतुर्णं लीलावितुनं धात्तः मुक्तिनं हिंसेषु ओं चण्डिकाय नमः स्वाहा। कमण्डलः जलाक्षेत्रः रुद्रवीर्याणः हतोजस्य।